परमवंदनीयान परमपूज्यान स्वामी चरणान एवंच विद्वद्गुरुवरान् प्रणिपत्य अहम अद्यतनदिवसे आदिरन्तेन सहिता तथा च हलन्त्यम् इति सूत्रार्थजन्यम् अन्योन्याश्रयदोषं परिहरामि। तच्च यथा एषा मन्त्या इतः इति प्रतिज्ञातम्। अत्र केन इत्सङ्गेति जिज्ञासायां हलन्त्यम् इति सूत्रेणैव सा वाच्या उपदेशे अन्त्यं हलित् स्यात् इति हि तदर्थः। अत्र च हल् पदेन चतुर्दशसूत्रस्य हल् इत्यस्य हल् धातुस्य न ग्रहणं न विभक्तौ तुष्माः इति सूत्रस्य वैर्थ्यापत्तेः तवर्गादीनाम् इत्वा प्राप्त्या प्राप्तौ सत्यां निषेधः इति रीत्या निषेधवैर्थ्यात् असिद्धः प्रतियोगिकाभावसम्भवः इत्युक्तिः अपि एतत् परैव। अतः अत्र हल्पदेन व्यञ्जनानां ग्रहणम् आवश्यकम्। हल्पदेन व्यञ्जनबोधस्य हल्पदे व्यञ्जनवर्णनिरूपितशक्तिज्ञानं विना असम्भवः। अतः तद्धर्मावच्छिन्नविषयकशाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्ननिरूपितवृत्तिविशिष्टज्ञानं कारणं। ज्ञाने वृत्तिवैशिष्ट्यञ्च स्वविषयकोद्बुद्धसंस्कारसामानाधिकरण्यस्वाश्रयपदविषयकत्वभयसम्बन्धेन इति नियमात्। न च कुशादिना हल्पदनिरूपितायाः व्यञ्जनवर्णनिष्ठायाः शक्तिर्ग्रहः तादृशकुशादीनाम् अभावात्। अतः हल्पदे व्यञ्जनवर्णनिरूपितशक्तिज्ञानम् आदिरन्तेन सहिता इत्यनेनैव कार्यम्। अन्तेनेता सहित आदिः मध्यगानं बोधकः इति हि तदर्थः। एतादृशसूत्रार्थबोधस्य घटितबुद्धौ घटज्ञानं कारणं वाक्यार्थज्ञाने पदार्थज्ञानं कारणम् इति नियमात् इत्पदनिरूपितशक्तिज्ञानं विना असम्भवः। इत्पदनिरूपितशक्तिज्ञानञ्च हलन्त्यम् इति सूत्रार्थबोधमन्त्रा न सम्भवति। एतत् सूत्रार्थबोधस्य पूर्वोक्तन्यायभ्यां हल् पदार्थज्ञानमन्त्रा न सम्पद्यते। हल् पदार्थज्ञानञ्च पुनः आदिरन्तेन सहिता इति सूत्रार्थबोधादीनं तदर्थबोधस्य इत्पदार्थज्ञानादीनः। इत्पदार्थज्ञानञ्च हलन्त्यम् इति सूत्रार्थबोधाधीनं तदर्थबोधस्य तदर्थबोधस्य हल् पदार्थज्ञानाधीनं तच्च पुनः प्रत्याहारसंज्ञाविधायकसूत्रार्थज्ञानाधीनम् इति लकारस्य इत्संज्ञायां सत्यां हल् प्रत्याहारसिद्धिः हल् प्रत्याहारसिद्धौ च सत्याम् इत्संज्ञेति हल् पदार्थज्ञानाधीनम् इत्पदार्थम् इत्पदार्थज्ञानाधीनञ्च हल् पदार्थज्ञानम् इति अन्योन्याश्रयदोषः। इदम् अत्र आकृतं ज्ञप्तौ उत्पत्तौ स्थितौ च अन्योन्याश्रयदोषो भवति। ज्ञप्तौ तावद् अत्रैव उत्पत्तौ बीजाङ्कुरयोः स्थितौ सिंहारण्ययोः इति सति च अन्योन्याश्रयाणि कार्याणि नेह प्रकल्प्यन्ते इति भाष्यात् एतस्य दोषस्य परिहारः आवश्यकः। अन्योन्याश्रयत्वञ्च परस्परसापेक्षत्वम्। कार्यस्य सिद्धिर्भवत्येव तत्र यथा सिंहेन वनस्य रक्षणं भवति। आमाम् वनेन च सिंहस्य रक्षणं तो सिंहरक्षणात्मिका क्रिया तत्र अन्योन्याश्रयदोषसत्त्वे भवत्येव। तो स्थितौ अन्योन्याश्रयदोषः कार्यस्य साधकम् एव अस्ति असाधकं नास्ति। अत्र अन्योन्याश्रयः अस्ति अन्योन्याश्रयदोषः नास्ति। अत्र अन्योन्याश्रयः अस्ति परन्तु अन्योन्याश्रयदोषः नास्ति तदनुसारेण तत्र गुण एव अन्योन्याश्रय अत्र तत्र ज्ञप्तौ एव दोषः अन्योन्याश्रयदोषाय न उत्पत्तिस्थितिः अत्रापि वर्तते तत्र राजकर्म करादिना वनस्थिति दाढे सति यथा राजकर्म करा सैनिका भवन्ति तैः यदि संरक्षितं भवति वनं तदानीमेव नापेक्षते अन्यथा तु घनवनस्थितिसत्त्वे सिंहस्थितिसत्त्वं सिंहस्थितिसत्त्वे घनवनस्थितिसत्त्वम्। अतः अत्र
तत्र तु अनादित्वं स्वीकृत्य भवति, अत्र अनादित्वं स्वीकृत्य न भवति। दोषः नास्ति इत्येव अत्र। अन्योन्याश्रयत्वञ्च परस्परसापेक्षत्वं स्वज्ञप्त्यधीनज्ञप्तिकत्वम् इति। तथा हि अलन्त्यम् इति एतत् वाक्यार्थबोधप्रयुज्य इत्पदार्थज्ञप्त्यधीनज्ञप्तिकत्वम् अल्पदार्थस्य अल्पदार्थज्ञप्त्यधीनज्ञप्तिकत्वम् इत्पदार्थस्य स्वम् अल्पदार्थज्ञप्तिः तदधीनज्ञप्तिः इत्पदार्थज्ञप्तिः तादृशज्ञप्तिकत्वम् इत्पदार्थे च कृत्वा पुनश्च ज्ञानम् स्वम् इत्पदार्थज्ञप्तिः तदधीनज्ञप्तिः अल्पदार्थज्ञप्तिः तादृशज्ञप्तिकत्वम् अल्पदार्थे च कृत्वा अल्पदार्थेत् पदार्थज्ञानयोः तद्वारा आदिरन्तेन सहिता अलन्त्यम् इति सूत्रार्थजन्यबोधः वा अन्योन्याश्रयदोष इति लकारे इति संज्ञाम् अबोधयित्वा अलाम् इति संज्ञाबोधनं पाणिनिः अयुक्तमिति। यत्तु स्वज्ञप्त्यधीनज्ञप्तिकत्वम् अन्योन्याश्रयत्वं तन्न प्रकृते तस्य लक्षणस्य तत्र तत्र न्यायादिग्रन्थेषु सत्त्वेपि प्रकृते तद् अनपेक्षत्वात् त्रिज्ञप्तिघटितलक्षणे गौरवात् अस्मद्गुरुप्राणाभिमतत्वात् लघुशब्देन्दुशेखरप्रसिद्धाटिकासु नागेशोक्तिप्रकाशिका वरवर्णिनी प्रवृत्तिषु द्विज्ञप्तिघटितलक्षणस्यैव उल्लेखात् च। अत्र यद्यपि सूत्रनिर्मातुः पाणिनेः अल्पदार्थेत् पदार्थो भयविषयकं ज्ञानमस्त्येव अन्यथा सूत्रनिर्माणानुभवति तथापि लक्षणैकचक्षुष्काणाम् अस्मदादीनां ज्ञाने अन्योन्याश्रयप्रसङ्गः न तु लक्ष्यैकचक्षुष्काणाम् आचार्याणां। तथा च अल्पदार्थेत् पदार्थज्ञानयोः परस्परसापेक्षत्वेन प्राप्तान्योन्याश्रयदोषपरिहाराय अन्तिमालसूत्रघटकस्य लकारस्य इत्संज्ञार्थम् आचार्येण तन्त्रेण एकशेषेण वा हलन्त्यम् इति सूत्रं सकृत् उच्चरितम्। बुद्धिस्त्वावृत्त्यैव एकेन वाक्येन अनेकार्थबोधः इति हलन्त्यसूत्र प्रौढमनोरमा शब्दरत्न प्रतिपादित सिद्धान्तदिशा अस्मदादीनां बोधाय हलन्त्यसूत्रावृत्तिः कृता दीक्षितमावागैः। अत्र तन्त्रत्वं नाम सकृत् उच्चरितत्वे सति अनेकार्थबोधकत्वम् इति। यथा अक्षयः भज्यन्तां भुज्यन्तां दिव्यन्ताम् इत्यत्र एकस्य एव अक्षपदस्य सकटाक्ष विविधकाक्ष क्रीडनाक्षाणां बोधः। अतः आवृत्त हलन्त्यसूत्रे उपदेशे जन्नासिकेत् इति सूत्रात् उपदेशे इति अनुवर्तते तद्बलात् च सूत्ररूपार्थलाभः। अतः मूले उक्तं हलन्त्यं हल् इति सूत्रे अन्त्यम् इति स्यात् इति। अतः आवृत्त हलन्त्यसूत्रे अनुवृत्तिद्वारा उपदेशे जन्नासिकेत् इति सूत्रे उपदेशग्रहणम् आवश्यकम् इति उपदेशग्रहणस्य वैयर्थ्यं प्रतिपादयन्तः प्रयोजनम् अन्विष्यन्तः परास्ताः। एवञ्च भगवता पाणिनिना एकम् एव अर्थद्वयबोधकं हलन्त्यम् इति सूत्रं तन्त्रेण पठितम्। आवृत्त्या च अस्मदादीनां बुद्धीणाम् अर्थबोधः। तत्र च प्रथमेन हल् सूत्रान्त्यम् इति स्यात् इत्यर्थकेन अन्विष्यन्तः परास्ताः। तत्र उपदेशग्रहणम् आवश्यकम् इति अन्ये परास्ताः। अतः एवञ्च भगवता पाणिनिना एकम् एव अर्थद्वयबोधकं हलन्त्यम् इति सूत्रेण तन्त्रेण पठितम्। आवृत्त्या च अस्मदादीनां बुद्धीणाम् अर्थबोधः। तत्र च प्रथमेन हल् सूत्रान्त्यम् इति स्यात् इत्यर्थकेन हलन्त्यसूत्रेण हल् सूत्रघटकस्य लकारस्य इत्संज्ञायां सत्याम् आदिरन्तेन सहिता इति सूत्रेण हल् पदार्थसिद्धौ जातायां द्वितीयेन उपदेशे अन्त्यं हलित् स्यात् इत्यर्थकेन हलन्त्यसूत्रेण अणादिप्रत्याहाराणां सिद्धिः। एवञ्च हल् पदनिष्ठ व्यञ्जनार्थ निरूपित शक्तिग्रहे जाते सकारादीनाम् अपि इत्वापत्तौ तद्वाराणाय न विभक्तौ तुस्मः इति सूत्रमपि सार्थकम्। न च हयवर्ट् इत्यादेः आवृत्त्या
श स सर् इत्यन्तं समुदायम् उद्दिश्य हल् इत्यनेन हल् संज्ञापि विधेयेति वाच्यं। दशसूत्रावृत्तौ गौरवात् इति लघुशब्देन्दुशेखरे नागोजी भट्टः। ननु उपदेशे इदन्त्यमिति अच् इति अनुनासिक इति च सूत्रत्रयमस्तु। आद्यस्य उपदेशे अन्त्यं हल् अच् इत्यर्थः। तेन णादीनाम् इत्संज्ञया अणादिसंज्ञा सिद्धिः। अनन्तस्या च इत्त्वविधानार्थम् उपदेशे जित् इत्यर्थकम् अच् इति द्वितीयं सूत्रम्। अनुनासिकस्य अपि अचः पूर्वसूत्राभ्याम् इत्त्वसिद्धौ सिद्धे सति आरभ्यमाणो विधिर्नियमाय कल्पते इति न्यायेन अच् चेत् इति भवति तर्हि अनुनासिक एव इति नियमकल्पनेन भूरु इत्यादौ न दोषः। एवञ्च हल् ग्रहणमपि न कर्तव्यं भवति अन्योन्याश्रयस्य नेति चेन्न। आर्षसूत्रस्य पारायणे पुण्यजनकत्वेन अनार्ष तादृशसूत्रकरणे पुण्यजनकत्वानापत्तेः। उक्तञ्च भाष्यकृता अपाणिनीयन्तु भवति इति। यदि च सूत्रभेदं तम् उपाचरन्ति यत्र तद् एव अन्यत् क्रियते भूय वा। यदि तद् एव उपसंहृत्य क्रियते तत्र नासौ सूत्रभेदः इति अच उपसर्गार्थः इति सूत्रभाष्यात् लाघवे सति सूत्रभेदो न दोषाय इत्युच्यते। तदापि योगविभागनियमज्ञापकाश्रयणे अतिगौरवाद् न हि वर्णाभिव्यक्तिजनककण्ठाद्यभिघातगौरवम् एव आदर्तव्यं न तु ज्ञानजनकमनुव्यापारगौरवम् इति राजज्ञास्ति। अतः हलन्त्यसूत्रावृत्तिः आवश्यकी एव। हलन्त्यम् इति अपहाय व्यञ्जनमन्त्यम् इति नेष्यते तदा न अन्योन्याश्रयदोषः नापि च गौरवम् इति त्वन्यत्। धन्यवादः।